प्रतिबोधितां भगवतां नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भगवद्वेषिणी नमोस्तुते व्यासविशालबुद्धे उल्लारविन्द्राय तपत्रनेत्रा एमत्रया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ध्यानमुद्राय कृष्णाय गीतामृतहृदे नमः सर्वोपनिषदोद्धावो दोद्धा गोपालनन्दनः वातो वत्सुतिर्बोद्धा दुग्धं गीतामृतं महत् वसुदेवसुतं देवं कंसचारोरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं भीष्मद्रोण तथा जयघटदला गान्धारनेलोपला शल्यग्राववती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामरिकर्णदोरमकला दुर्योधनावर्तिनी सूर्तेन खलु पाण्डवैरनदी कैवक्यकेशवः पाराशर्यपतच्चदोजममलं गीतामृतं लोकटं नानानाकरकेसरं हरिकटा सम्बोधना बोधितं लोके सज्जनशपदेरहरः पेप्रियनानम्बुजा दोयाकारकपङ्कजं कलिमला प्रध्वंसयस्नेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविज्ञानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं